यो नमः। इदानीम् ईक्षत्यधिकरणम् इति अधिकरणम् आरभ्यते। तत्र सांख्याः पूर्वपक्षिणः प्रायेण सांख्यानामेव खण्डनम् अत्र ब्रह्मसूत्रभाष्ये बहुधा कृतम्। सूत्रकाराः एव सांख्यमतं पूर्वपक्षीकृत्य बहुत्र सिद्धान्तं स्थापयन्ति। प्रधानमल्लनिबर्हणन्यायेन इति भाष्यकारैरेव उच्यते। प्रधानमल्लनिबर्हणन्यायः इत्युक्ते अनेकैः मल्लैः सह युद्धे कर्तव्ये तेषु मध्ये यः प्रधानमल्लः सः पराजितश्चेत् अन्येपि स्वयमेव पराजिताः भवन्ति इति न्यायेन प्रकृते किं भवति, मुख्यपूर्वपक्षी इति सांख्यः स्थापितः वर्तते। अतः तमेव निराकृत्य प्रायेण बहुत्र सिद्धान्तः समर्थ्यते। अत्र छान्दोग्ये षष्ठाध्याये सदेव सौम्येदमग्र आसीत् इति उपक्रमस्थं वाक्यं विषयवाक्यं। तस्मिन् वाक्ये सच्छब्देन अचेतनप्रधानमेव गृह्यते न तु परमात्मा इति सांख्यानां वादः। तं पक्षं निराकर्तुम् अधिकरणम् आरभ्यते। तत्र तु सत् इति किल शब्दः अस्ति। सत् शब्दः न तु विशिष्य कुत्रापि शक्तः। सत् इति शब्दस्य परमात्मनि शक्तिः इति तथा वक्तुं न शक्यते। तर्हि सदिति प्रतीयमानं यत्किञ्चित् सत्त्वविशिष्टं किमपि ग्रहीतुं शक्यते। अचेतनप्रधानम् अथवा मूलप्रकृतिः एक एव पदार्थः। सांख्यैः जगत्कारणत्वेन अभिमतः पदार्थः स एव अत्र प्रतिपाद्यते इति स्वीकर्तव्यम् इत्यस्य अभिप्रायस्य निराकरणाय अधिकरणम् आरभ्यते। पठामः इदानीं। तत्र पूर्वपक्षसूत्रम् इति आरम्भे नास्ति। आरम्भे सिद्धान्तेन आरम्भः, पश्चात् पूर्वपक्षसूत्रमस्ति। तर्हि आरम्भे किञ्चित् उपक्रमरूपेण भाष्यकाराः सांख्यानां मतं निरूपयन्ति। एवं तावत् वेदान्तवाक्यानां ब्रह्मात्मावगतिप्रयोजनानां ब्रह्मात्मनि तात्पर्येण समन्वितानाम् अंतरेणापि कार्यानुप्रवेशं ब्रह्मणि पर्यवसानमुक्तं। कार्यानुप्रवेशं विनैव वेदान्तवाक्यानां ब्रह्मणि तात्पर्येण समन्वयो भवति इति एतावता सम्यक् प्रतिपादितं। ब्रह्म च सर्वज्ञं सर्वशक्ति जगदुत्पत्तिस्थितिनाशकारणम् इत्युक्तम्। एतदपि उक्तं। सांख्यादयस्तु परिनिष्ठितं वस्तु प्रमाणान्तरगम्यमेव इति मन्यमानाः प्रधानादीनि कारणान्तराणि अनुमिमानाः तत्परतयैव वेदान्तवाक्यानि योजयन्ति। सर्वेष्वेव वेदान्तवाक्येषु सृष्टिविषयेषु अनुमानेनैव कार्येण कारणं लिलक्षयिषन्ति इति। लिलक्षयिषन्ति इति सांख्यादयस्तु इति आरब्धं खलु। सांख्यादयः अथवा लिलक्षयिषितम् इति कथमस्ति पाठः? तर्हि इति योजनीयम्, अन्यथा अन्वयो न भवति। अस्तु, कथञ्चित् भवतु तत्र। अस्तु, तेषां मतं किमस्ति? परिनिष्ठितं वस्तु प्रमाणान्तरगम्यं भवति। अयं वादः पूर्वमपि आसीत्। तर्हि भवता ब्रह्मकारणवादः उच्यते वेदान्तिना, परन्तु जगत्कारणत्वेन अभिमतं वस्तु यदि परिनिष्ठितं वस्तु स्वीक्रियते, सिद्धं वस्तु, सिद्धे वस्तुनि मानान्तरस्यापि अवकाशः वर्तते।
रूपादिरहितत्वेन प्रत्यक्षं यदि न भवति तथापि अनुमानं भवत्येव। एवञ्च प्रत्यक्षेण अवगन्तुं न शक्यते इति उच्यतां। जगत्कारणं किम् इति तु प्रत्यक्षेण अवगन्तुं न शक्यते, मास्तु अनुमानेन अवगन्तुं शक्यते। कथम् अनुमानम् इत्युक्ते प्रपञ्चस्य स्वरूपं दृष्ट्वा तदनुरूपं किञ्चित् कारणं कल्पनीयम् अनुमानेन। सत्त्वरजस्तमोगुणात्मकः वर्तते प्रपञ्चः, नाम उत्पद्यमानः प्रपञ्चः सर्वोऽपि सत्त्वरजस्तमोगुणात्मकः अस्ति। एवञ्च तत् कारणेनापि सत्त्वरजस्तमोगुणात्मकेन भवितव्यम् इति कृत्वा तादृशमेव किञ्चित् कारणम् अनुमानेन प्रथमतः साधयिष्यामः। जगत् किमपि अनुमानं वदामः, जगत् जन्यप्रपञ्चः सत्त्वरजस्तमोगुणात्मक इत्युक्ते त्रिगुणात्मककारणकः। त्रिगुणात्मकत्वात् त्रिगुणात्मककारणकः अनुमातुं शक्यते। किञ्चित् अनुमानं कल्पयन्तु। एतादृशेन केनचित् अनुमानेन किमपि वस्तु त्रिगुणात्मकं जगत्कारणत्वेन सिद्ध्यति। अनुमानेन सिद्धं विषयं श्रुतिरपि अनुवदति, एवं सांख्यानां मतम्। एवञ्च श्रुतिस्तु स्वातन्त्र्येण कमपि अर्थं न बोधयति, किन्तु अनुमानेन यत् अवगतं तदेव अनूद्य तस्य अनुमोदनं करोति श्रुतिः इति तदुच्यते। सांख्यादयस्तु परिनिष्ठितं वस्तु प्रमाणान्तरगम्यमेव इति मन्यमानाः। प्रमाणान्तरगम्यमेव इत्युक्ते प्रमाणान्तरगम्यमपि इत्यर्थः। प्रमाणान्तरेणैव गम्यम् इति अभिप्रायो नास्ति, प्रमाणान्तरगम्यम् अपि भवति, प्रमाणान्तरगम्यमेव भवति अप्यर्थे। इदानीम् उक्तं खलु अनुमानापेक्षया प्रमाणान्तरं किम्? अनुमानं प्रमाणान्तरं प्रत्यक्षापेक्षया न, श्रुत्यपेक्षया। प्रत्यक्षेण जगत्कारणं किमपि न अवगन्तुं शक्यते। सकलजगत्कारणं चिन्त्यमानमस्ति, मूलकारणं चिन्त्यमानमस्ति। यस्य कस्यचित् कारणं प्रत्यक्षेण लभ्यते, जगतो मूलकारणं किमित्यन्विष्यमाणे तत्र प्रत्यक्षप्रमाणस्य व्यापारो नास्ति इति तेपि अङ्गीकुर्वन्ति। परन्तु अनुमानप्रमाणस्य व्यापारो वर्तते। तर्हि प्रमाणान्तरगम्यमपि भवति, केवलं श्रुत्यैकगम्यम् इति यद्भवता उक्तं तन्न, किन्तु प्रमाणान्तरगम्यमपि इति वक्तव्ये प्रमाणान्तरगम्यमेव इत्युक्तं। प्रमाणान्तरगम्यमपि इति मन्यमानाः प्रधानादीनि कारणान्तराणि अनुमिमानाः, अनुमानेन साधयन्तः तत्परतया वेदान्तवाक्यानि योजयन्ति। प्रथमतः अनुमानेन किञ्चित् निश्चित्य वेदान्तवाक्यानि तत्परतया नयन्ति। सर्वेष्वेव वेदान्तवाक्येषु सृष्टिविषयेषु अनुमानेनैव कार्येण कारणं लिलक्षयिषितम् इति। इत्युक्ते वेदान्तवाक्यानामपि अयमेव आशयः इति। वेदान्तवाक्यानि कथं योजयन्ति इत्युक्ते वेदान्तवाक्यम् एवमेव अपूर्वविधिवत् जगत्कारणम् इदमेव इति उपदिशन्ति इति न। वेदान्तवाक्यमपि कार्यं दृष्ट्वा कारणम् अवगच्छ इत्येव अस्मान् उपदिशन्ति इति। अन्नेन सौम्यशृङ्गेन अपोमूलमन्विच्छ, अद्भिस्सौम्यशृङ्गेन तेजोमूलमन्विच्छ, तेजसा सौम्यशृङ्गेन सन्मूलमन्विच्छ इति खलु वेदान्तवाक्यं वर्तते। तर्हि इमानि वेदान्तवाक्यानि किं कुर्वन्ति? कार्यं दृष्ट्वा कारणम् अवगच्छ इत्येव अस्मान् उपदिशन्ति। इदमेव जगत्कारणम् इति साक्षात् स्वातन्त्र्येण बोधयितुं नेच्छन्ति। अन्नेन सौम्य, हे सौम्य, षष्ठाध्याये एव अत्रैव विद्यमानं वाक्यं। हे सौम्य, अन्नेन अन्नशब्दस्य पृथिवी अर्थः। पृथिवी विद्यमानेषु भूतेषु स्थूलपदार्थः। पृथिवीं दृष्ट्वा तस्य कारणीभूतं अन्नेन शुङ्गेन, शुङ्गशब्दस्य कार्यम् इत्यर्थः। अन्नरूपेण शुङ्गेन तस्य कारणम् अवगन्तुं यत्नं कुरु, एवं बोधनं क्रियते। तस्य तदपि पुनः कार्यं
तस्मात् तस्य कारणं तस्यापि कारणम् एवं रूपेण मूलकारणं प्रति गच्छ इति वेदान्तवाक्यानि अस्मान् उपदिशन्ति। तथा च स्वातन्त्र्येण किमपि जगत्कारणं मानान्तर अगम्यं जगत्कारणं बोधयितुं वेदान्तवाक्यानाम् उद्यमो नास्ति इति तस्य मतं। सर्वेष्वेव वेदान्तवाक्येषु सृष्टिविषयेषु अनुमानेन इव कार्येण कारणं निलक्षयिषितं। वाक्यान्तरं भवतु सम्यगेव। प्रधानपुरुषसंयोगाः नित्यानुमेयाः इति सांख्या मन्यन्ते। प्रधानपुरुषसंयोगाः सांख्यमतं किमस्ति? जगत्कर्ता इति कश्चन ईश्वरः नाङ्गीकर्तव्यः, ईश्वरो नाङ्गीक्रियते। चेतनास्तु अङ्गीक्रियन्ते जीवाः। तत्र अदृष्टवद् आत्मसंयोगेन परमाणुषु क्रिया जायते इति वैशेषिकाः वदन्ति खलु। नाम ईश्वरोपि ईश्वरेच्छया इति ते अधिकं योजयन्ति। ईश्वरेच्छापि अपेक्षते। ईश्वरस्तु कश्चन नियन्ता अस्ति। तादृशस्य ईश्वरस्य इच्छया परमाणुषु क्रिया जायते। ईश्वरस्य इच्छा कुतः? प्राणिनां भोगार्थं। तर्हि प्राणिनाम् अदृष्टं वर्तते, जीवानाम् अदृष्टमपि तत्र कारणम्। अदृष्टवन्तः इमे जीवाः सन्ति, अदृष्टवन्तः इमे जीवाः सन्ति, तेषां जीवात्मनां संयोगः परमाणुषु वर्तते। विभुत्वात् जीवात्मनां संयोगः अस्ति। एवञ्च अदृष्टवतां जीवात्मनां परमाणुषु संयोगः। ईश्वरश्च तत्र नियन्ता कश्चन। तदीय इच्छया परमाणुषु क्रिया जायते। द्विणुकोत्पत्तिः इत्येवं क्रमेण प्रपञ्चोत्पत्तिं वर्णयन्ति। सांख्याः तत्र किं परिष्कुर्वन्ति इत्युक्ते परमाणुस्थाने अचेतनप्रधानं स्थापयन्ति। परमाणुद्वयसंयोगः इति स्थाने अचेतनप्रधानस्य परिणामः इति स्थापयन्ति। परमाणुद्वयसंयोगः इति मास्तु परिच्छिन्नत्वे संयोगः वक्तव्यः। अत्र तु अपरिच्छिन्नस्य यदा कारणत्वं वक्तव्यं तदा अपरिच्छिन्नस्य एकदेशपरिणामः वक्तव्यः इति रीत्या अचेतनप्रधानस्य परिणामः इति तत् परिवर्तयन्ति। तस्य नियन्ता कश्चन ईश्वरः अपेक्षते इति तु त्यजन्ति। अदृष्टवद् आत्मसंयोगः अपेक्षते इति तु स्वीकुर्वन्ति। अदृष्टवद् आत्मा इत्युक्ते जीवात्मा। जीवात्मनां सम्बन्धस्तु अपेक्षते। जीवात्मनां सम्बन्धं विना अचेतनप्रधानस्य परिणामो न भवति। जीवात्मानस्तु नियन्तारः न, ते नियन्तुं न प्रभवन्ति। यतः सर्वज्ञाः न। मम कीदृशमदृष्टमिति स एव न जानाति। परन्तु अदृष्टवताम् अनेकेषां जीवात्मनां पुरुषाणां संयोगः प्रधानेन सह वर्तते। तादृशसंयोगवत् प्रधानं स्वयमेव जीवस्य कृते भवति। प्रधानं विभु अस्तु, तद् अङ्गीक्रियते। ईषद्वैलक्षण्यमस्ति। परिणममानः विभुः सः, अचेतनं परिणममानं विभु। निरवयवस्य इति निरवयवस्य प्रधानस्य परिणामः कथम् इति प्रश्नः भवति। निरवयवस्य प्रधानस्य परिणामः कथम् इत्युक्ते निरवयवत्वं नास्त्येव। निरवयवत्वं नास्ति इत्येव समाधानं। सत्त्वरजस्तमो गुणा एव तस्य अवयवाः इति। सत्त्वरजस्तमो गुणात्मकत्वात् अत्यन्तं निरवयवत्वम् इति नास्ति। तर्हि अनित्यत्वं स्यात् इति प्रष्टव्यम्। अनित्यत्वं नाम स्वरूपेण स्वरूपोच्छेदः स्यात् इत्युक्ते तथा न। तत्र आरम्भक अवयवाः एते न भवन्ति। आरम्भक अवयवत्वेव अनित्यत्वं। सावयवत्वेन अनित्यत्वम् इति व्यवहारः कुत्र इत्युक्ते आरम्भक अवयवाः सन्ति चेत् अनित्यत्वम् इति व्यवहारः। अत्र तु सत्त्वरजस्तमो गुणाः अचेतनप्रधानस्य अवयवाः इति उच्यते चेदपि ते आरम्भकाः अवयवाः न भवन्ति। गुणः इति केवलं कथनमात्रं। वैशेषिकभाषया गुणः इति तथा न बुद्धौ न स्थापयन्तु। अंशाः इत्यर्थे। तत्र गुणः इति द्रव्यं गुणः इति एवं परिभाषा न। तस्यैव किञ्चित् कश्चन अंशः अनेकात्मकत्वम्। आम्,
अविद्यास्थलेपि समानमिदम् अविद्यायाः कथं परिणामः इति पृष्टे अस्माकं मते अनेकात्मकत्वात् इत्येव इदमेव वक्तव्यम् अनेकात्मकत्वं परिणामित्वे प्रयोजकं तदस्ति अचेतनप्रधानस्य सत्त्वरजस्तमो गुणात्मकत्वात् अनेकात्मकत्वं वर्तते तस्मात् परिणामः सम्भवति इदमेव समाधानं दीयते एवञ्च मूलप्रकृतिः एका एव सत्त्वरजस्तमो गुणात्मिका सा अनेकपदार्थाकारेण परिणमते आचार्य अनारब्धक अवयवतः कस्यचित् पदार्थस्य उदाहरणं वर्तते वा लोके इदमेव एतादृशपदार्थे एव वक्तव्यः न न न नाम एतत्तु इदानीं नाम एतत् सिद्धं नास्ति खलु सिद्धं नाम सिद्धः कश्चन पदार्थः वर्तते एव तत् किं भवति कुत्रचित् वैशेषिकाः अपि अवयविनं न कल्पयन्ति कुत्रचित् अवयवी इतिवत् भाति परन्तु इदानीं माला इति अस्ति किल माला पुष्प रज्ज्वादीनां समुदायः इति तादृशस्थले अनेकात्मकत्वमस्ति व्रीहिपुञ्जः अस्ति व्रीहिपुञ्जः एकः अवयवी इव दृश्यते परन्तु सः तत्र अवयवैः अवयवी आरभ्यते इति नास्ति अवयवीः अवयवी न आरभ्यते इति वैशेषिका अपि स्वीकुर्वन्ति अनेके व्रीहयः पुञ्जस्य अवयवाः इति व्यवहारो नास्ति यथा बौद्धाः वदन्ति किल अवयवसमुदाय एव अवयवी इतिवत् कुत्रचित् वैशेषिका अपि तथा स्वीकुर्वन्ति अवयवा एव एवं समुदायरूपेण तिष्ठन्ति इति तत्र आम् तत्र किं भवति कः विशेषः तत्र इत्युक्ते तादृशस्थले अन्त्यावयवित्वं नास्ति अन्त्यावयवित्वम् अवयवी एव न भवति इतोपि तस्य उपरि उपरि परिणामाः सम्भवन्ति विन्यासविशेषः भवति नाम व्रीहिसम्पुञ्जः एकः तिष्ठति अद्य एकरूपेण तिष्ठति श्वः अन्यरूपेण तिष्ठति एतत् सर्वं भवति अनेकात्मकत्वात् तस्य किं भवति अवयवानाम् इतस्ततः विन्यासविशेषः सम्भवति इति तादृशमेव कल्पनीयं तदुभयवादिसम्मतम् इत्युक्ते एतादृशमेव वक्तुं शक्यते अस्तु आरम्भक अवयवः इति न भवति इति मया कुतः उक्तं तत्र अवयवी नाङ्गीक्रियते इति तावन्मात्रेण कथञ्चित् उदाहरणं सम्भवति एवञ्च अचेतनप्रधानम् इति एतादृशं वस्तु वर्तते तत्र पुरुषस्य संयोगः अस्ति पुरुषस्य संयोगो नाम जीवात्मनः अदृष्टवतां जीवात्मनां सम्बन्धः तत्र अस्ति सम्बन्धमात्रेण अचेतनप्रधानं तेषां जीवात्मनां कृते परिणामान् करोति एवं जगदुत्पत्तिः न शक्यते ईश्वरेच्छा इति वक्तुं न शक्यते ईश्वरे एव नास्ति सर्वदा अस्ति सर्वदा संयोगः अस्ति इति कृत्वा सर्वदा परिणमते इति नास्ति यतोहि वैशेषिकैः किं क्रियते वैशेषिकैः किं क्रियते तत्रापि सर्वदा संयोगः अस्ति ईश्वरेच्छा अपि नित्या नैयायिकमते ईश्वरेच्छा अपि नित्या अतः किं कर्तव्यम् अदृष्टमेव नियामकमिति वक्तव्यं जीवानाम् अदृष्टं नियामकमिति वक्तव्यं तद्वदेव अत्रापि अदृष्टं नियामकं भोगादृष्टं यावत्पर्यन्तं न उपरमते तावत्पर्यन्तं परिणामः भोगादृष्टे उपरते अपरिणामः प्रलयः एवं व्यवस्था कर्तव्या तत्रापि कश्चित् जीवः मुक्तश्चेत् तस्य कृते पुनः परिणामाः न क्रियन्ते तस्य मनः नष्टम् इत्यस्य कोऽर्थः तत्र महत्तत्वम् अचेतनप्रधाने विलीनं कस्यचित् पुरुषस्य योगोक्तचित्तवृत्तिनिरोधाद्युपायेन तदीयं मनः कारणे विलीनं चेत् इतः परं तस्य कृते परिणामो नापेक्षते भोगादृष्टमेव नास्ति तस्य कृते परिणामो नापेक्षते अन्ये जीवाः सन्ति तेषां कृते परिणमते प्रलयकालेपि सजातीयपरिणामः इति अङ्गीक्रियते नित्यं परिणममानस्वभावत्वम् अचेतनप्रधानस्य उक्तं
एतदर्थमेव साङ्ख्यकारिकायां प्रसवधर्मी इति विशेषणं दत्तं। सामान्यम् अचेतनं प्रसवधर्मी इति। प्रसवधर्मी इत्युक्ते प्रसवः परिणामः, परिणामरूपधर्मः नित्यसम्बद्धः तत्र अस्ति। नित्यसम्बन्धं सूचयितुं तत्र कर्मधारयात् मत्वर्थीयप्रत्ययः स्थापितः इति। नियमेन परिणमते इति। परिणामं विना नैव तिष्ठति। कथं नियमेन परिणमते इत्युक्ते प्रलयो न स्यात् इति चेत् तथा न। तत्र विभागं कुर्वन्ति। प्रलयकाले सजातीयपरिणामः, सृष्टिकाले विजातीयपरिणामः इति। अस्य कोऽर्थः इति चेत् सत्त्वगुणः प्रलयकाले सत्त्वगुणात्मकान् एव परिणामान् करोति। रजोगुणः रजोगुणात्मकमेव परिणामं करोति। एवं रीत्या प्रलयकाले। सृष्टिकाले एतेषां परस्परं मिश्रणं जायते। त्रयाणां गुणानां मिलित्वा कार्यजनकत्वं, त्रयाणां गुणानां मिलित्वा किञ्चित् कार्यजनकत्वं यत्र भवति, किञ्चित् उद्देशेन परिणामो यदा भवति तदानीं सृष्टिकालः। एतद्विहाय तत्तत् किं सजातीयान् एव परिणामान् करोति चेत् सः प्रलयः इति एवं तेषां कल्पनं वर्तते। अपेक्षितम् अंशम् अहं तदा तदा वदामि साङ्ख्यमते। इदानीं साङ्ख्यग्रन्थस्तु अस्माभिः न पठ्यते इति कृत्वा इदम् अवगन्तव्यं खलु मध्ये। इदं पठित्वा स्वयमेव युष्माभिः ग्रन्थम् अवगन्तुं शक्यते। साङ्ख्यग्रन्थः कारिकादिकं पठनीयम्। अपेक्षितांशान् तदा तदा वदामि। साङ्ख्यादयस्तु परिनिष्ठितं वस्तु प्रमाणान्तरगम्यमेवेति मन्यमानाः। इदं जातं खलु। प्रधानपुरुषसंयोगाः नित्यानुमेया इति साङ्ख्या मन्यन्ते। प्रधानपुरुषयोः संयोगः, प्रधानस्य पुरुषैः सह संयोगः, अतः बहुवचनमुक्तम्। अनेके संयोगाः वर्तन्ते। प्रधानपुरुषसंयोगाः अथवा प्रधानं पुरुषः अनयोः संयोगश्च तथा भवतु। अवश्यं न, जीवात्मा एव। जीवात्मा एव। किमर्थं तत् ईश्वरः इति किमर्थं पुनः पुनः भ्रमो जायते भवतः? मया बहुवारम् इदं दृष्टं। भवतः ईश्वरः तत् नाङ्गीक्रियते एतैः। ईश्वरः नाङ्गीक्रियते इति वक्तुमेव क्लेशः वा? प्रधानपुरुषसंयोगाः, पुरुषः जीवात्मा, नित्यानुमेयाः इति साङ्ख्या। नित्यम् अनुमेयाः, तत्र मानान्तरं नास्ति। मानान्तरं नास्ति इत्युक्ते श्रुतिस्तु अनुवदति। अनुमानसिद्धम् अनुवदन्ति श्रुतिः। प्रधानपुरुषसंयोगाः नित्यानुमेयाः इति साङ्ख्या मन्यन्ते। काणादास्तु साङ्ख्यानां मतम् उक्तं। काणादाः किं कुर्वन्ति? काणादाः वैशेषिकाः। काणादास्तु एतेभ्य एव वाक्येभ्यः ईश्वरं निमित्तकारणम् अनुमिमीते। अनुमिमते इति अपेक्षते खलु। काणादाः अत्र अनुमिमीते इति लिखितम्। काणादास्तु एतेभ्य एव वाक्येभ्यः इत्येव किल अस्ति। ईश्वरं निमित्तकारणम् अनुमिमते। यानि वेदान्तवाक्यान्यादाय तत्र साङ्ख्याः अचेतनप्रधानं कल्पयन्ति, तानि वाक्यानि आदाय साङ्ख्याः न वैशेषिकाः ईश्वरं निमित्तकारणम् अनुमिमते। इत्युक्ते ईश्वरस्य अङ्गीकारः साङ्ख्यमते नास्ति, वैशेषिकमते अस्ति। सः ईश्वरः कश्चन कर्ता चेतनः अपेक्ष्यते एव, अन्यथा केवलस्य अचेतनप्रधानस्य परिणामो न भवति इत्यालोचयन्तः तत्र ईश्वरः निमित्तकारणं कर्तृत्वेन कश्चन वर्तते इति ईश्वरस्य अनुमानं कुर्वन्ति। अणुश्च समवायिकारणं। समवायिकारणम् अणवः मूलसमवायिकारणम् इति। एवम् अन्येपि तार्किकाः वाक्याभासयुक्त्याभासावष्टम्भाः पूर्वपक्षवादिनः इह उत्तिष्ठन्ते। इयं सामान्यतः अवतारिका, केवलम् ईक्षत्यधिकरणस्य कृते अवतारिका इति नास्ति।
अतः वैशेषिकाः अपि गृहीताः इदानीम् अन्येपि तार्किकाः इत्युक्ते तर्केण तत्त्वं कल्पयन्तः अन्येपि भवन्ति बौद्धाः अपि तार्किकाः श्रुतिं साक्षात् आश्रित्य ते न प्रवर्तन्ते तर्कम् आश्रित्य प्रथमतः कल्पयन्ति अन्येपि तार्किकाः वाक्याभासयुक्त्याभास अवष्टम्भाः वाक्याभासः वेदान्तवाक्यमेव स्वीकृत्य तदीयं पक्षं योजयन्ति उपस्थापयन्ति तर्हि वेदान्तवाक्यं वाक्याभासः इति कथमुच्यते प्रामाणिकं वाक्यं किल इत्युक्ते हेत्वाभासः इति कुतः उच्यते कश्चन हेतुः इदानीं पाषाणवत्वं पर्वतो वह्निमान् पाषाणवत्वात् इत्युक्ते अयं हेत्वाभासः उच्यते खलु पाषाणवत्वं हेतुर्न भवति वा भवति अन्यस्य कस्यचित् साधने हेतुर्भवति अस्य साधने हेतुर्न भवति इति अन्यस्य साधने उपयोक्तव्यः हेतुः अस्य साधने उपयुक्तश्चेत् हेत्वाभासः एवमेव अन्यत्र तात्पर्यकं वाक्यं अन्यतात्पर्यकत्वेन यदा योज्यते तदा वाक्याभासः वाक्याभासयुक्त्याभास अवष्टम्भाः पूर्वपक्षवादिनः इह उत्तिष्ठन्ते तत्र पदवाक्यप्रमाणज्ञेन आचार्येण वेदान्तवाक्यानां ब्रह्मावगतिपरत्वप्रदर्शनाय वाक्याभासयुक्त्याभास प्रतिपत्तयः पूर्वपक्षीकृत्य निराक्रियन्ते पदवाक्यप्रमाणज्ञेन आचार्येण केन सूत्रकारस्य विषये भगवत्पादैः उच्यते पदवाक्यप्रमाणज्ञेन आचार्येण सूत्रकारेण भगवता बादरायणेन वेदान्तवाक्यानां ब्रह्मावगतिपरत्वप्रदर्शनाय वाक्याभासयुक्त्याभासप्रतिपत्तयः एतादृशाः भ्रमाः पूर्वपक्षीकृत्य निराक्रियन्ते इदानीम् ईक्षत्यधिकरणस्य विशिष्य पूर्वपक्षः आरच्यते तत्र सांख्याः प्रधानं त्रिगुणम् अचेतनं जगतः कारणम् इति मन्यमानाः आहुः किमाहुः यानि वेदान्तवाक्यानि सर्वज्ञस्य सर्वशक्तेर्ब्रह्मणो जगत्कारणत्वं दर्शयन्ति इति अवोचः त्वम् अवोचः वेदान्तवाक्यानि सर्वज्ञस्य सर्वशक्तेर्ब्रह्मणो जगत्कारणत्वं दर्शयन्ति इत्यवोचः तानि प्रधानकारणपक्षेऽपि योजयितुं शक्यन्ते अत्र अपिशब्दः एवकारार्थकः अन्यथा सौहृदं प्रदर्शितम् इति स्यात् भवन्तः ब्रह्मणि योजयन्तु वयं तु अचेतनप्रधाने योजयामः तत्राप्यस्तु अत्राप्यस्तु इति पूर्वपक्षो भवति वा न प्रधानकारणपक्षे एव योजयितुं शक्यन्ते इत्यर्थः इदानीं तर्हि एते ब्रह्मणः गुणाः ब्रह्मणः धर्माः अत्र अचेतनप्रधाने योजनीयाः सर्वज्ञत्वं सर्वशक्तिमत्वं जगत्कारणत्वम् एतत् सर्वम् अचेतनप्रधानस्य कथम् अचेतनत्वादेव कथम् एतत् सङ्गच्छते इति अस्माकं प्रश्नो भवति तत्र सः स्वपक्षं निरूपयति सर्वशक्तित्वं तावत् प्रधानस्यापि स्वविकारविषयम् उपपद्यते प्रधानं सर्वशक्ति इति वक्तुं शक्यते कुतः शक्तिर्नाम का घटे न मृदि घटजननानुकूलशक्तिरस्ति तन्तुषु पटजननानुकूलशक्तिरस्ति इति वक्तव्यम् अन्यथा तन्तुभ्यः घटो जायेत मृदः पटो जायेत इत्युक्ते नास्ति तत्रैव भिन्नाः शक्तयः सन्ति इति का इयं शक्तिर्नाम अतिरिक्तपदार्थ इति न यत्र कार्यं तादात्म्येन सूक्ष्मरूपेण वर्तते तत् सूक्ष्मरूपमेव शक्तिः कारणगता शक्तिः सांख्यमतरीत्या कार्यं कारणे उत्पत्तेः प्रागेव सूक्ष्मरूपेण वर्तते अयमेव सत्कार्यवादः इत्युच्यते कार्यं सोत्पत्तेः पूर्वं सूक्ष्मरूपेण तादात्म्येन अस्ति इदमेव सूक्ष्मरूपं शक्तिः इत्यनेन उच्यते तर्हि सर्वं जगत् अचेतनप्रधानस्य परिणामः खलु तर्हि सर्वं जगत् सूक्ष्मरूपेण अचेतनप्रधाने तिष्ठति इति वक्तुं शक्यते तर्हि सर्वशक्तिमत्वम् अचेतनप्रधानस्य उपपद्यते इति पङ्क्तिः योजनीया इदमेव अत्र विवक्षितं सर्वशक्तित्वं तावत् प्रधानस्यापि स्वविकारविषयम् उपपद्यते
स्वीयाः खलु सर्वेपि विकाराः स्वीयाः इति कृत्वा तेषां सर्वेषामपि तत्र सूक्ष्मरूपम् अचेतनप्रधानतादात्म्येन वर्तते इति कृत्वा तदेव अचेतनप्रधानतादात्म्यापन्नं सूक्ष्मरूपमेव शक्तिः इति उच्यते इति कृत्वा अचेतनप्रधानस्य सर्वशक्तिमत्वम् उपपद्यते। एवं सर्वज्ञत्वमपि तत् कथम् अचेतनस्य सर्वज्ञत्वं कथं शङ्का भवति कथम् इति पृच्छति। उपपादनं क्रियते। यत्तु ज्ञानं मन्यसे स सत्त्वधर्मः। ज्ञानमिति कः पदार्थः इति उच्यतां वेदान्तिना वक्तव्यं। गीताप्रमाणं खलु तव सत्त्वात् सञ्जायते ज्ञानम् इति तत्र अस्ति। सत्त्वं नाम गुणः। तर्हि सत्त्वगुणात् ज्ञानं जायते इति गीतायाम् उक्तम् इति स्पष्टं। सत्त्वगुणश्च अचेतनप्रधानस्य धर्मः खलु। तर्हि सत्त्वगुणी वर्तते अचेतनप्रधानं। तर्हि सत्त्वगुणात्मकत्वादेव अचेतनप्रधानस्य ज्ञानं भवति। तावदेव सत्त्वात् सञ्जायते ज्ञानम् इति स्मृतेः। तेन च सत्त्वधर्मेण ज्ञानेन सत्त्वम् इति धर्मी वस्तुगत्या सत्त्वम् इति धर्मः इति नापेक्षते। सत्त्वात्मकम् अत एव सत्त्वात्मकम् इति व्यवहारः साङ्ख्यानां। सत्त्ववत् इति न अचेतनप्रधानं सत्त्वात्मकम्। अचेतनप्रधानस्यैव स्वरूपान्तर्गतं तद् सत्त्वगुणः। तस्य धर्मः ज्ञानं तस्य परिणामः इत्यस्य अर्थकः सत्त्वगुणावच्छेदेन अचेतनप्रधानस्य यः परिणामः सः ज्ञानम् इति वक्तुं शक्यते। सत्त्वात् सञ्जायते ज्ञानमिति स्मृतेः। तेन सत्त्वधर्मेण ज्ञानेन कार्यकरणवन्तः पुरुषाः सर्वज्ञाः योगिनः प्रसिद्धाः। लोके दृष्टान्तं च दर्शयति। योगिनः महामहिमशालिनः योगिनः सर्वज्ञाः इति लोके प्रसिद्धिरस्ति। कुतः ते सर्वज्ञाः इत्युक्ते तेषां सत्त्वगुणः अन्येन गुणद्वयेन अनभिभूतः वर्तते। सः प्रकर्षं गतः। सत्त्वस्य प्रकर्षः यावान् जायते तावता ज्ञानं जायते इति लोके व्यवहारः अस्ति। तेन च सत्त्वधर्मेण ज्ञानेन कार्यकरणवन्तः पुरुषाः योगिनः प्रसिद्धाः। कार्यकरणवन्तः इत्युक्ते कार्यं शरीरं करणम् इन्द्रियाणि। अस्माकमपि कार्यकरणानि वर्तन्ते कार्यं करणं च वर्तते। परन्तु तथा महिमा न दृश्यते। किञ्चित् किञ्चित् ज्ञायते। यावान् सत्त्वगुणस्य उत्कर्षः तावत् ज्ञायते। केवलस्य आत्मनः तत्र विशेषणं किमर्थं दत्तं नाम केवलस्य पुरुषस्य ज्ञानं भवति वा न भवति इति। तत् स्वप्रकाशम् इति स्वीक्रियताम्। जायमानं ज्ञानं किमिति उच्यतां तत् खलु इदानीं विचारणीयं। स्वरूपज्ञानविषये चर्चा न। अत एव उच्यते भवता ब्रह्मणः जगत्कारणत्वम् उच्यते। ब्रह्मणः स्वरूपज्ञानम् अस्तु स्वरूपज्ञानं मम पक्षेपि पुरुषस्य वर्तते। जीवात्मा स्वप्रकाशः। भवता तु परमात्मा जीवात्मा परमात्मा स्वप्रकाशः। परमात्मनः जगत्कारणत्वं वक्तव्यं। परमात्मनः जगत्कारणत्वं वक्तुं तस्य सर्वज्ञत्वं वक्तव्यं खलु। सर्वज्ञत्वं वक्तव्यं कथं निरूप्यते। स्वप्रकाशत्वाद् वा तथा न सर्वोपादानत्वात् किञ्चित् परिणाममादाय खलु वक्तव्यं। माया परिणमते विचार्यमाणे एतत् सदृशमेव त्वयापि उच्यते। अचेतनप्रधानस्य स्थाने माया स्थाप्यते। अचेतनप्रधानस्य परिणामाः भवन्ति मायायाः परिणामाः भवन्ति त्वया उच्यते। एवञ्च ब्रह्मणः परमात्मनः स्वरूपज्ञानमादाय सर्वज्ञत्वव्यवस्थापनं न क्रियते। किन्तु त्वयापि एवमेव कर्तव्यं। मायापरिणामः एवं रूपेण सकलविषयकपरिणामाः भवन्ति। तादृशपरिणामवान् परमात्मा भवति। तस्मात् सः सर्वज्ञः। सर्वज्ञो नाम सर्वविषयकज्ञानवान् इति खलु। तर्हि अचेतनप्रधानस्यापि भवति। साक्षादेव भवति। साक्षादेव परिणामाः तस्य भवन्ति। अत्र तु परमात्मनः सर्वज्ञत्वं वक्तव्यं चेत् तस्यैव परिणाममादाय वक्तुं न शक्यते। तस्य उपाधेः परिणाममादाय मायायाः परिणामाः भवन्ति। तादृशमायापरिणामाः अस्मिन् आध्यासिकसम्बन्धेन वर्तन्ते। एतत् सर्वम् उक्त्वा क्लेशेन त्वया योजनीयं। परमात्मनः सर्वज्ञत्वं
सर्वज्ञानवत्वं ज्ञानस्वरूपत्वं त्वया अनायासेन वक्तुं शक्यते। सर्वविषयकज्ञानवत्वं वक्तव्यं चेत् तवापि आयासः वर्तते। कस्य आयासः न्यूनः इत्युक्ते ममैव आयासः न्यूनः, तव आयासः अधिकः इति साङ्ख्यः वदति। कुतः? इदानीम् उक्तरीत्या माया इति कश्चन उपाधिः, तस्य परिणामाः भवन्ति। तादृशपरिणामाः ब्रह्मणि अध्यस्ताः वर्तन्ते इति कृत्वा ब्रह्म सर्वज्ञम् इति वक्तव्यं। मम तु क्लेशः एव नास्ति, मायास्थाने अचेतनप्रधानं मम वर्तते, तस्य परिणामः तस्यैव परिणामाः इति कृत्वा तान् परिणामान् आदाय अचेतनप्रधानं सर्वज्ञम् इति वक्तव्यं वा वदिष्यामि इति पश्यतु। तेन च सत्त्वधर्मेण ज्ञानेन कार्यकरणवन्तः पुरुषाः सर्वज्ञाः योगिनः प्रसिद्धाः। योगिनः कार्यकरणवन्त एव अचेतनसहकारेणैव तेपि सर्वज्ञाः इति तदर्थम्। अचेतनपदार्थस्य सहकारं विना तेपि सर्वज्ञाः न भवन्ति, केवलचैतन्यं सर्वज्ञं न भवति। तर्हि किं जातं? तत्र तस्य यः कार्यकरणसङ्घातः वर्तते तत्र सत्त्वगुणोत्कर्षो जातः इति कृत्वा ते योगिनः सर्वज्ञाः जाताः इत्येव। सत्त्वस्य हि निरतिशयोत्कर्षे सर्वज्ञत्वं प्रसिद्धं, तदेव उपपाद्यते। सत्त्वस्य निरतिशयोत्कर्षे जीवात्मानः एव गृहीतः, सत्यं। लोकेपि तथैव व्यवहारः इति। जीवात्मानः अपि केवल आत्मानः न सर्वज्ञाः, सर्वज्ञत्वपदवीं न अलङ्कुर्वन्ति, किन्तु अचेतनसहकारेणैव। अचेतनस्य कः विशेषः इत्युक्ते तत्र सत्त्वगुणः वर्तते। तत्रत्यः सत्त्वगुणः यदा प्रकर्षं गच्छति तदा तत्साहाय्येन अयं सर्वज्ञः इति लोके व्यवह्रियते। वस्तुगत्या सर्वज्ञत्वं कस्य? अचेतनस्यैव इति तथा आनयन्ति। सत्त्वस्य हि निरतिशयोत्कर्षे सर्वज्ञत्वं प्रसिद्धम्। इदं किमुच्यते? अस्माकमपि मध्ये एकदेशिनः योगिनः ईश्वरम् अङ्गीकुर्वन्तः तेपि कथं वदन्ति? साङ्ख्यानां सुहृदः भवन्ति खलु योगिनः, प्रक्रियाम् इमां स्वीकुर्वन्ति, ईश्वरम् अधिकम् अङ्गीकुर्वन्ति। अस्तु, ते ईश्वरम् अङ्गीकुर्वन्तु, तथापि ते अस्माकं सुहृदः इति साङ्ख्याः प्रदर्शयन्ति। तैरपि ईश्वरस्य सर्वज्ञत्वं कथं निरूपितमिति दृश्यताम्। तत्र निरतिशयं सर्वज्ञबीजम् इति योगसूत्रं। स पूर्वेषामपि गुरुः कालेन अनवच्छेदात्, तस्य निरतिशयं सर्वज्ञबीजम् इति सूत्रमस्ति। तत्र सत्त्वस्य निरतिशयोत्कर्षे सर्वज्ञत्वं प्रसिद्धमिति। तत्र ईश्वरस्य यः सत्त्वगुणः, तैरपि योगशास्त्रेपि सत्त्वगुणस्य उत्कर्षमादायैव निरतिशयम् उत्कर्षमादाय ईश्वरस्य सर्वज्ञत्वं ते वर्णयन्ति इति तदत्र प्रसिद्धिपरत्वेन आनीतं। सत्त्वस्य हि निरतिशयोत्कर्षे सर्वज्ञत्वं प्रसिद्धं। ये योगिनः ईश्वरं सर्वज्ञं कल्पयन्ति ते अपि सत्त्वगुणस्य निरतिशयम् उत्कर्षम् आदायैव सर्वज्ञत्वम् ईश्वरस्य कल्पयन्ति इत्यर्थः। न केवलम् अस्य अकार्यकरणस्य पुरुषस्य सत्यं सम्यक् न केवलस्य अकार्यकरणस्य पुरुषस्य उपलब्धिमात्रस्य सर्वज्ञत्वं किञ्चिज्ञत्वं वा कल्पयितुं शक्यं? नैव शक्यते। केवलम् उपलब्धिमात्रस्य स्वप्रकाशस्य इत्यर्थः। कार्यकरणसङ्घातरहितस्य सर्वज्ञत्वं वा अल्पज्ञत्वं वा किमपि न भवति, ज्ञत्वमेव न भवति, ज्ञानरूपत्वं भवति, ज्ञानवत्वं न भवति न वक्तुं शक्यते। त्रिगुणत्वात् तु प्रधानस्य सर्वज्ञानकारणभूतं सत्त्वं प्रधानावस्थायामपि विद्यते इति। पश्यतु, त्रिगुणत्वात् तु प्रधानस्य, प्रधानं तु त्रिगुणात्मकम् इति कृत्वा सर्वज्ञानकारणभूतं सत्त्वं, सर्वस्यापि ज्ञानस्य कारणभूतः यः सत्त्वगुणः तत् प्रधानावस्थायामपि विद्यते। प्रधानावस्था इत्युक्ते केवलावस्था, साम्यावस्था। प्रलयकाले प्रधानावस्था इत्युच्यते, नाम साम्यावस्था भवति। तस्याम् अवस्थायां सर्वज्ञत्वं भवति वा इत्युक्ते विद्यते। एतेषां जीवानां वा परमात्मनः वा प्रलयावस्थायां सर्वज्ञत्वं त्वया न निरूपयितुं शक्यते इति। जीवाः ये योगिनः ते
प्रलयावस्थायां कार्यकारणसङ्घातवन्तः न भवन्ति। परमात्मा अपि मायापरिणामान् न कुर्वन्ति, न करोति। प्रलयावस्थायां माया तु स्तिमिता तिष्ठति परमात्मनः। तर्हि प्रलयावस्थायां त्वया परमात्मनः सर्वज्ञत्वं न निरूपयितुं शक्यते। ये योगिनः आपेक्षिकसर्वज्ञाः, आपेक्षितसर्वज्ञत्वाः योगिनः, तेषामपि प्रलयावस्थायां किमपि भवति वा? नास्ति। मम तु कः विशेषः? प्रलयावस्थायामपि अचेतनप्रधानस्य सर्वज्ञत्वं निरूपयितुं शक्यते। कथम् इत्युक्ते, किं नाम सर्वज्ञत्वं? सत्त्वगुणपरिणामः खलु। सत्त्वगुणस्य निरतिशयोत्कर्षः अपेक्षते, सः अत्र अस्ति। परिणामो भवति वा? तदपि भवति। मया पूर्वोक्तरीत्या सजातीयपरिणामान् लभन्ते इति कृत्वा परिणामस्य सत्त्वादेव प्रलयावस्थायामपि सर्वदा सर्वज्ञम् अचेतनप्रधानम् इति मया एव सम्यक् निरूपयितुं शक्यते इति सा वदति। एतत् सर्वं पश्यन्तु, तदानीं भगवत्पादैरेव आनीतमिति भाति। तत्र तदा साङ्ख्यकारिकां विहाय कोऽपि ग्रन्थः नास्ति एतेषां काले। तत्त्वकौमुद्यादिकमपि पश्चादागतं वाचस्पतिमिश्रैः लिखितं। ततः प्राक् साङ्ख्यग्रन्थाः एव आसन् वा न ज्ञायते। इदानीम् उपलब्धान् ग्रन्थान् आदाय पश्यामश्चेत् ततः प्राक् भगवत्पादानां कालात् प्राक् साङ्ख्यकारिका इयम् एका एव अस्ति। अन्यत् किमपि कदाचित् तत् प्रवादात् श्रुतं स्यात्। अन्यथा एवं साङ्ख्यमतस्य किं तस्यापि परिष्कारः कृतः इति तत्पक्षे स्थित्वा एवं योजयितुं शक्यते, एवं योज्यताम् इति तेषामपि अनुग्रहः कृतः वर्तते। इदमादाय पश्चात् साङ्ख्यमतम् इति साङ्ख्यग्रन्थेषु भगवत्पादैरुपदिष्टं मार्गमादाय साङ्ख्यग्रन्थाः निर्मिताः इत्येव। तर्हि एवं मया योज्यते इति साङ्ख्यस्य पक्षः। त्रिगुणत्वात् प्रधानस्य सर्वज्ञानकारणभूतं सत्त्वं प्रधानावस्थायामपि विद्यते इति प्रधानस्य अचेतनस्यैव सतः सर्वज्ञत्वम् उपचर्यते। वेदान्तवाक्येषु अचेतनस्यैव सतः सर्वज्ञत्वम् उपचर्यते। प्रधानस्य अचेतनस्यैव सतः वेदान्तवाक्येषु सर्वज्ञत्वम् उपचर्यते। अवश्यञ्च त्वयापि सर्वज्ञं उपचर्यते किमर्थम् इति चेत् तथा नास्ति। साक्षात् अचेतनप्रधानवाचकशब्दस्तु नास्ति। चेतनस्य सर्वज्ञत्वं प्रतिपादयन्ति इव वेदान्तवाक्यानि दृश्यन्ते। तानि वाक्यानि वस्तुगत्या परीक्ष्यमाणे अचेतनस्यैव सर्वज्ञत्वं प्रतिपादयन्ति इति एवं नेतव्यमस्ति। यथा वेदान्तवाक्यानां नयने कश्चन श्रमः तस्य वर्तते। वेदान्तवाक्यानां स्वपक्षे आनयने कश्चन क्लेशः तस्य वर्तते। अतः कश्चन उपचारः वक्तव्यः इति। एतावता तत्र इदं सः सूचयति, युष्माकं कोऽपि क्लेशो नास्ति इति न। वेदान्तवाक्यानां स्वपक्षे योजने सर्वेषामपि क्लेशो वर्तते इत्येव तस्य पूर्वपक्षिणाम् आशयः। अस्माकं तु अत्यन्तं सुलभं। वेदान्तवाक्यानि अस्माकमेव पक्षे अत्यन्तं स्वरसानि इति युष्माभिः गर्वः न कर्तव्यः इत्यपि तस्य अभिप्रायः। कुतः इत्युक्ते, त्वयापि ब्रह्मणः सर्वज्ञत्वं वक्तव्यं चेत् पूर्वोक्तः श्रमः सोढव्यः। किं जगत्कारणत्वं निर्गुणस्य ब्रह्मणः मुख्यम् इति वक्तुं शक्यते वा? न शक्यते खलु इति सः पृच्छति। काल्पनिकं किल उच्यते? किमर्थं? क्लेशः वर्तते, तस्य परिणामादिकं नास्ति, सत्त्वगुणः नास्ति, निर्धर्मकत्वात् निर्गुणत्वात्। तर्हि सत्त्वगुणवन्तम् अन्यं कञ्चन पदार्थं स्वीकृत्य कथञ्चिदानेतव्यं। ब्रह्मणोऽपि सर्वज्ञत्वं सर्वज्ञानवत्वं स्वरूपं स्वप्रकाशमिति कृत्वा इदं न सर्वज्ञत्वं नाम। सर्वज्ञत्वं नाम सर्वज्ञानवत्वं तन्निरूप्यताम् इत्युक्ते वेदान्तवाक्यान्यादाय निरूपयितुं यदा त्वया यत्नः क्रियते तवापि क्लेशः समानः इति। मम तु अधिको विशेषः युक्त्या युक्तिरपि तत्र सहकारिणी वर्तते। त्वया तु वेदान्तैकवेद्यम् इत्येवम् अपूर्वविधित्वं स्वीकृत्य एवं वेदान्तवाक्यानि एवं
उपदिशन्ति तावन्मात्रेण अन्यदेव किमपि नास्ति इति मम तु युक्तिसहकृतवाक्यानि वर्तन्ते तर्हि इदं खलु मतं प्रामाणिकं भविष्यति एवं पूर्वपक्षिणाम् आशयः तदुच्यते पश्यन्तु अवश्यञ्च त्वयापि सर्वज्ञं ब्रह्म अभ्युपगच्छता सर्वज्ञानशक्तिमत्वेनैव सर्वज्ञं त्वम् अभ्युपगन्तव्यं किल न तु स्वरूपज्ञानेन इति स्वरूपप्रकाशमात्रेण सर्वज्ञत्वं न वक्तव्यं न हि सर्वविषयं ज्ञानं कुर्वदेव ब्रह्म वर्तते किमुक्तं ब्रह्म स्वरूपज्ञानेन सर्वविषयकं ज्ञानं कुर्वदेव वर्तते जनयदेव सर्वदा वर्तते इति वक्तुं शक्यते वा न शक्यते तथा न वक्तुं शक्यते त्वयापि कुतः इत्युक्ते तथा हि ज्ञानस्य नित्यत्वे पश्यन्तु सर्वदा ब्रह्मणः सर्वज्ञत्वं त्वया वक्तुं शक्यते वा न वा परीक्षितां सर्वदा ब्रह्म सर्वज्ञम् इति यदि त्वया उक्तं स्यात् तर्हि ब्रह्मणः सर्वज्ञत्वं नित्यम् इत्युक्तं स्यात् नैयायिकवत् ईश्वरस्य सर्वज्ञत्वं नित्यं सर्वदा ईश्वरः सर्वज्ञः इति त्वया अङ्गीकृतं स्यात् इष्टापत्तिः इति त्वया न वक्तव्यं तत्र कारणं वदति ज्ञानस्य नित्यत्वे ज्ञानक्रियां प्रति स्वातन्त्र्यं ब्रह्मणो हीयेत अर्थः ज्ञायते वा ज्ञानस्य नित्यत्वे ज्ञानक्रियां प्रति ब्रह्मणः स्वातन्त्र्यं कर्तृत्वं न भवति कर्तृकारकं न भवति ज्ञानक्रियां प्रति परमात्मा कर्तृकारकम् इति वक्तुं न शक्यते कर्तृकारकं चेत् स्वतन्त्रकर्ता इति स्वातन्त्र्यं निरूपयितुं शक्यते यदि कर्तृकारकं न भवति तर्हि तत् ज्ञानक्रियां प्रति स्वतन्त्रम् इति वक्तुं न शक्यते ज्ञानक्रिया कर्तृत्वम् आश्रयत्वमेव भवतु धात्वर्थाश्रयत्वमेव भवतु तत्र तादृश आश्रयत्वेन तस्य कर्तृकारकत्वम् उच्यते वा न वा उच्यते इति वक्तव्यं चेत् तद् ज्ञानक्रियायाः जन्यत्वम् अपेक्षते नित्यं प्रति कारकं भवति वा नित्यां काञ्चन क्रियां नित्या क्रिया एव नास्ति नित्यां क्रियां प्रति कारकम् इति न घटते क्रियाजनकत्वं कारकत्वम् अतः ज्ञानस्य प्रथमतः अनित्यत्वं वक्तव्यं परमात्मनः अपि यत् ज्ञानं तद् अनित्यमिति वक्तव्यं तादृश अनित्यज्ञानं प्रति अस्य कर्तृत्वं वक्तव्यं तेन स्वातन्त्र्यम् उपपादनीयम् अन्यथा स्वातन्त्र्यमेव न स्यात् जातं वा ज्ञानस्य नित्यत्वे ज्ञानक्रियां प्रति स्वातन्त्र्यं ब्रह्मणो हीयेत अथ अनित्यं तदिति ज्ञानक्रियाय अथ अनित्यं तत् इत्युच्यते तर्हि एतद् दोषपरिहाराय भवता किं वक्तव्यं तदनित्यम् इति वक्तव्यम् अथ अनित्यं तत् इति अथ शब्दः पूर्वप्रकृतापेक्षः अयमेव अथ शब्दः पूर्वप्रकृतापेक्षा अथ शब्दो नाम अयमेव अथ अनित्यं तत् इति ज्ञानक्रियायाः उपरमे यदि एवम् उच्यते तर्हि ब्रह्म ज्ञानक्रियायाः सकाशात् पञ्चमी उपरमेतापि कदाचित् इत्युक्ते ज्ञानं विनापि तिष्ठति इति वक्तव्यं ज्ञानक्रियायाः सकाशात् उपरमेतापि ब्रह्म उपरमेत ज्ञानक्रियां विनापि तिष्ठेत् तदा तदानीं ब्रह्म सर्वज्ञम् इति भवता उच्यते वा न वा न शक्यते इति आपतति तथापि वक्तव्यं चेत् कश्चित् मार्गः मया उपदिश्यते यदा ज्ञानं ब्रह्मणि नास्ति पश्यन्तु सः वेदाध्यायी इत्युच्यते वेदज्ञः इत्युच्यते किं वेदं स्मरन्नेव अस्ति वा नास्ति तत् स्मर्तुम् अपेक्षिता शक्तिरस्ति इति कृत्वा भवान् वेदज्ञः शक्तिमत्वेन खलु किं सर्वदा वेदज्ञः इति उच्यते सर्वदा वेदज्ञः इति कथं वेदं स्मरन्नेव अस्ति वा सर्वाणि वाक्यानि किं युगपत् स्मर्तुं शक्यन्ते सर्ववेदवाक्यविषयकज्ञानं कुर्वदेव आस्ते वा सर्वदा नास्ति तर्हि तत् शक्तिमत्वम् आदाय सर्वदा वेदज्ञोऽहम् इति व्यवहारः उपपादनीयः सः व्यवहारप्रामाणिकः परन्तु तत् ज्ञानजननशक्तिमत्वम् आदाय वक्तव्यं तत् उच्यताम् इति सर्वज्ञानशक्तिमत्वेनैव सर्वज्ञत्वम् आपतति त्वयापि परमात्मा सर्वज्ञः इत्युक्ते सर्वज्ञानशक्तिमान् इत्येव त्वयापि वक्तव्यं मयापि तद् वक्तुं शक्यते इति अचेतनप्रधानवादी वदति मयापि तद् वक्तुं शक्यते अपि च
प्रागुत्पत्तेः सर्वकारकशून्यं ब्रह्म इति त्वया इष्यते त्वया। प्रागुत्पत्तेः उत्पत्तेः प्राक् सर्वकारकशून्यं ब्रह्म एकमेव अग्रे आसीत् इति खलु उच्यते। तर्हि कारकाणि न सन्ति, तस्य एकाकी तिष्ठति। सः पदार्थः मयापि सृष्टेः पूर्वम् अचेतनप्रधानम् एकाकी तिष्ठति इति स्वीक्रियते। एकाकी नाम चेतनाः जीवाः सन्ति, अन्यत् किमपि नास्ति। परन्तु मम कः विशेषः, इदमेव अचेतनप्रधानं परिणमते इति मया वक्तुं शक्यते। त्वया तु ब्रह्म परिणमते इति वक्तुं शक्यते वा? न शक्यते। तर्हि तवैव क्लेशः। अपि च प्रागुत्पत्तेः सर्वकारकशून्यं ब्रह्म इष्यते त्वया। न च ज्ञानसाधनानां शरीरेन्द्रियादीनाम् अभावे ज्ञानोत्पत्तिः कस्यचित् उपपन्ना। अयं क्लेशः तव अस्ति। सर्वकारकशून्यत्वे ज्ञानसाधनानां शरीरेन्द्रियादीनाम् अभावे ज्ञानोत्पत्तिः कस्यचित् भवति वा? सामान्यतस्तु लोकरीत्या विचार्यमाणे न भवति। तर्हि किं कर्तव्यं त्वया? ज्ञान सर्वज्ञत्वं किञ्चित् उपाध्यन्तरम् आदाय भवतापि कः उपायः आश्रियते? कार्यकरणाद्यभावेपि माया वर्तते इति कथञ्चित् योजनीयं। तर्हि मायाम् आदायैव त्वया सर्वज्ञत्वं वक्तुं शक्यते इत्यागतं। तर्हि तद्धेतोरेव तद्धेतुत्वेति न्यायेन मायैव सर्वज्ञा भवतु इतिवत् मया किं क्रियते? मायास्थाने अचेतनप्रधानम् अङ्गीकृतम्। अचेतनप्रधानमेव सर्वज्ञम्। अपि च प्रधानस्य अनेकात्मकस्य परिणामसम्भवात्। पश्यतु, इदमेव आदाय मया उच्यते। अनेकात्मकत्वमेव परिणामित्वे तन्त्रम्। प्रधानस्य अनेकात्मकस्य परिणामसम्भवात् कारणत्वोपपत्तिः मृदादिवत्। मृदादिवत् कारणत्वम् उपपद्यते अनेकात्मकत्वस्य सत्वात्। आरम्भक अवयवशून्यत्वेपि अनेकात्मकत्वस्य सत्वात् तस्य परिणामसम्भवः मृदादिवत्। न असंहतस्य एकात्मकस्य ब्रह्मणः। ब्रह्मणस्तु जगत्कारणत्वं वक्तव्यं चेत् ब्रह्म अनेकात्मकं नास्ति, असंहतं कूटस्थनित्यम् इति इदानीमेव उक्तं। तर्हि तस्य अनेकात्मकत्वाभावादेव परिणामो न सम्भवति, त्वयापि नाङ्गीक्रियते। तर्हि मायायाः जगत्कारणत्वं, ब्रह्मणो जगत्कारणत्वं वक्तुं माया इति अन्यः कश्चन उपाधिराश्रयणीयः इति तव क्लेशः। मम तु तथा नास्ति। अचेतनप्रधानमेव साक्षात् जगत्कारणम् इति वक्तुं शक्यते। इति अचेतनस्यैव जगत्कारणत्वं युक्त्या सिद्धम्। एवं तर्काः यदा पर्यालोच्यन्ते एतैस्तर्कैः अचेतनप्रधानस्यैव जगत्कारणत्वं सिद्धं चेत् तदनुवादिनी श्रुतिः तर्क अविरुद्धा भवति। तर्क अविरुद्धा भवति इति कृत्वा तस्याः श्रुतेः तर्कसहकृतायाः प्राबल्यात् सा श्रुतिः अचेतनप्रधानस्यैव जगत्कारणत्वं यथा श्रुत्यापि उच्येत तथा श्रुतिवाक्यानि योजनीयानि। त्वदुक्तपक्षस्तु तर्करहितः इति कृत्वा तर्केण विरुद्धः। तस्मात् तद् ब्रह्मणः जगत्कारणत्वं वेदान्तवाक्यैः बोध्यते इति वक्तुं न शक्यते इति पूर्वपक्षः। अस्ति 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 मृदः अनेके धर्माः सन्ति किल, तावदेव अनेकात्मकत्वं नाम तावदेव। यत्किञ्चित् अनेकतादात्म्यम् अनेकात्मकत्वं। मृदः स्वगतगुणक्रियादिभिः अनेकात्मकत्वमस्ति। तत्र आरम्भक अवयवत्वमपि अस्ति, सत्यम्। आरम्भक अवयवत्वं वर्तते इति कृत्वा मृदः परिणाम उपपादने कोऽपि क्लेशो नास्ति। परन्तु आरम्भक अवयवत्वं परिणामित्वे प्रयोजकं न। प्रयोजकं तु अनेकात्मकत्वमेव। अनेकात्मकत्वं तु मृदः स्वगतगुणक्रियादिभिः वर्तते। अनेके गुणाः सन्ति, अनेकाः क्रियाः सन्ति, तावता अनेकात्मकत्वं सिद्ध्यति, परिणामः सम्भवति। एवम् अचेतनप्रधानस्यापि त्रिगुणात्मकत्वात् परिणामः सम्भवति इति अचेतनप्रधानस्य जगत्कारणत्वं निरूपणीयं। वेदान्तवाक्यमपि तदेव अनुमोदते इति वक्तव्यम्। ओम शम्भर्मः शन्नो भवति।